ओम श्री गुरुभ्यो नमः। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भा शङ्कराचार्यमध्यमा अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ओम गणनाथ सरस्वती रवि शुक्र बृहस्पति पंचैतां संस्मरे नित्यं वेदवाणीं प्रवर्तये। ओम अथर्ववेदस्य शङ्खमणिः सूक्तम्। ओम बाताजातो अन्तरिक्षविद्युतो ज्योतिषस्परे सनो हिरण्यजा शङ्खः कृशानः पात्वं हासः यो अग्रतो रोचनानां समुद्रादधिजग्जिषे शङ्खेन हत्वा रक्ष्यां क्षत्रिणो विसहामहे शङ्खेनामीवाममातिं शङ्खेनोत सदान्वा शङ्खो नो विश्वभेषजः कृशानः पात्वं हासः दिविजातः सामुद्रजः सिन्धुतस्पर्या भ्रूतः स नो हिरण्यजा शङ्ख आयुष्प्रतराणो मणिः समुद्राज्जातो मणिर्वृत्राज्जातो दिवाकरः सो अस्मान् सर्वतः पातु हेत्यादेवा सुरेभ्यः हिरण्यानामेकोऽसि सोमा त्वमधिजग्निषे रथे त्वमासि दर्शत ईषुधौ रोचनस्त्वं प्रण आयुषितारिषत् देवानामस्थीकृशानं बभूव तदा मन्वच्चारत्यप्स्वा अन्तः तत्ते बध्नाम्यायुषे वर्चसे बलाय दीर्घायित्वाय शतशारदाय कार्सनस्त्वाभिरक्षतु। अथ अथर्ववेदस्य अनटवान् सूक्तम्। ओम अनटवान्दाधार पृथिवीमुतद्यामानटवान्दाधारोर्वा अन्तरिक्ष्यम् अनटवान्दाधार प्रदिशः षडुर्वीरानटवान् विश्वं भुवनमाविवेश अनटवानिन्द्रस्य पशुभ्यो विजष्टे त्रयाञ्चक्रो विमीमीते अध्वानः भूतं भाविष्यद् भुवना दुहाना सर्वा देवानां चरतिव्रतानि इन्द्रो जातो मानुष्ये स्वन्वरघर्मस्तप्तश्चारतिशो शूचानः सुप्रजासंसौदारेण सर्षद्यो नास्नीयादनडुहो विजानन् अनड्वान् दूहे सुकृतस्य लोक ऐनं प्याययति पवमान पुरस्ताद् पर्जन्यो धारा मरुत ऊधो अस्य यज्ञः पयो दक्षिणा दोहो अस्य यस्य नेशे यज्ञपातिर्न यज्ञो नास्य दाते से न प्रातिग्रहीता यो विश्वजित् विश्वभृत् विश्वकर्मा घर्मं नो ब्रूतयतमश्चतुष्पाद् येन देवास्वरारुरुहित्वा शरीरममृतस्य नाभिम्
तेनागे स्म सुकृतस्य लोकं घर्मस्य व्रतेन तपसा यशस्य वाह इंद्रो रूपेणाग्निर्वहेन प्रजापतिः परमेष्ठी विराट विश्वानरे अक्रमद वैश्वानरे अक्रमता नडु ह्यक्रमद सोदृंह्य यतसो धारयत मध्यामे तदा नडुहो यत्रैषव आहितः एतावदस्य प्राचीनं यावान् प्रत्यङ् समाहितः यो वेदा नडुहो दोहान् सप्तानुपदस्वतः प्रजाञ्च लोकञ्चाप्नोति तथा सप्त ऋषयो विदुः पद्विश्येदीमावक्रामन्निराञ्जङ्घाद्भिर्क्युदम् श्रमेणा नड्वान् कीलालं कीनासश्चाभिगच्छतः द्वादशबायेतारात्रिर्वत्या आहु प्रजापतेः तत्रोपब्रह्मयो वेद तद्वा नडुभो व्रतम् दुहे सायं दुहे प्रातर्दुहे मध्यं दीनं परि दोहाये अस्य संयन्दितान् विद्वानोपदस्वतः हरिः ओम्।